नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा मेल्पत्तूर नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् पृथुचरितमिति अष्टादशतमः दशकात् समुद्धृतः षष्ठतमः श्लोकः अहमत्र पठामि। भूयस्थां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि तानि स्वच्छन्दं सुरभितनुम् अदुदूहस्त्वम्। अथ श्लोकस्य पदच्छेदः। भूयः तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनि अभिलषितानि तानि स्वच्छन्दं सुरभितनुम् अदुदूहः त्वम्। अनन्तरं श्लोकस्य अन्वयः। भूयः निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु यानि अन्नानि अभिलषितानि तानि सुरभितनुं त्वं स्वच्छन्दम् अदुदूहः। अन्ते श्लोकस्य सारांशश्च। अनन्तरं भवान् निजवंशमुख्यान् गोवत्सरूपेण सङ्कल्प्य सुराद्यैः तेषां सम्यक् उचितमनोहरभाजनेषु रोचमानानि भोजनानि गोस्वरूपिण्याः भूमेः दोहयति स्म। धन्यवादः।